ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यसंवृतपुण्डरीकाक्षं सभयाभ्यन्तरः शुचि अतिनीलघनश्यामं नलिनायत्लोचनमस्मरामि पुण्डरीकाक्षं तेन सनातो भवाम्यहम्। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि। ॐ पुण्डरीकाक्षा पुनातु ॐ पुण्डरीकाक्षा पुनातु ॐ पुण्डरीकाक्षा पुनातु। फिर से जल लीजिए आचमन हेतु। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ ऋषिकेशाय नमः। गोविंदाय नमो नमः। हाथ धो लीजिए। ओम फिर से हाथ में जल लेकर के भू शुद्धि हेतु ये प्रक्रिया। ओम पृथ्वीति मंत्रस्य मेरु पृष्ठर्षिः सुतलं छन्दः कुर्मो देवता सन् पवित्र करणे विनियोगः। हाथ में जल लेकर के जहाँ बैठे हैं चारों तरफ शुद्धि हेतु इसको छिड़किए। ओम पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारयां मां देवी पवित्रं कुरु च आसनम। दीप प्रज्वलित नहीं किया तो दीप प्रज्वलित करें। दीपो ज्योतिः परम ब्रह्म दीपो ज्योति जनार्दनः दीपो हर्तु मे पापं शुभ दीप नमोस्तुते। शुभं करोतु कल्याणम आरोग्यं सुख संपदं शत्रुबुद्धि विनाशाय च दीप ज्योति नमोस्तुते। वहनि देवाय दीपपात्राय नमः। भोदिवस्देवस्वरूपं त्वं कर्म साक्षिः अविगणकृत यावत् पूजां समृद्धि साधना कर्म समाप्ति तावत् त्वं सुस्थिरो भव। ॐ दीपेभ्यो नमः। पुष्पक्षतानि च समर्पयामि। ॐ दीपेभ्यो नमः। बाएं हाथ की हथेली पे जल लेकर के दाहिने हाथ से ढक लीजिए। ओम अपासर्पन्तु ते भूता ये भूता भुवि संस्थिता ये भूता विघ्न कर्तारस्ते नश्यन्तो शिवाज्ञया। अपाक्रमान्तु भूतानि पिशाचाः सर्वतो दिशं सर्वेषाम् अविरोधेन परं ब्रह्म करं समारम्भे। ॐ प्राच्ये नमः, आग्नेये नमः, दक्षिणाय नमः, नैऋत्ये नमः, प्रतीच्ये नमः, वायव्ये नमः, उदीच्ये नमः, ॐ ईशान्ये नमः, ॐ ऊर्ध्वाय नमः, भूमि नमः। बाएं पैर की एड़ी से पृथ्वी पे 3 बार प्रहार। अब जहाँ शिखा है हाथ रखिए। ओम चिद्रूपिणी महामाये दिव्य तेजः समन्विते तिष्ठ देवी शिखा मध्ये तेजो वृद्धिं कुरुष्व मे। हाथ में पुष्प अक्षत जल ले लीजिए और स्वस्ति वाचन करते हैं। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पया पृथिव्यां पयौषधीषु पयोदिवि अंतरिक्षे पयोधाः पयस्वती प्रदिशन्तु मह्यम्। ॐ विष्णोरराटमसि विष्णो शन्पत्रेस्थो विष्णो स्यूवसि विष्णो ध्रुवसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निदेवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रो देवता दित्या देवता मरुतो देवता विश्वदेवा देवता बृहस्पतिः देवता इंद्रो देवता वरुणो देवता। ॐ द्यौः शान्तिः अंतरिक्षगुं शान्तिः पृथिवी शान्तिः आपः शान्तिः औषधया शान्तिः वनस्पतयः शान्तिः विश्वदेवाः शान्तिः ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति तामा शान्तिरेधि। ॐ यतो यता समीहते ततो नो अभयं कुरु शं नः कुरु प्रजाभयो भयं न पशुभय सुशान्ते भवतु। ॐ विश्वानि देव सविता दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ शान्ति शान्ति शान्तिः। सर्वारिष्टशान्तिर्भवतु। ॐ एतद् शान्ति भवतु। हाथ जोड़िए, सिर झुका करके गणेश जी और अन्य देवताओं का स्मरण करते हुए आशीर्वाद प्राप्त करते हैं। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। प्रधानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो गुरुभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्ना तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्ना उपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। वक्रतुण्ड महाकाय कोटि सूर्ये समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाये तनो हरिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते अङ्घ्रियुगं स्मरामि। लाभार्थेषां जयस्तेषां कुतुस्तेषां पराजया येषामिन्दीवरश्यामो हृद्यस्थो जनार्दन। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिः मते मम। सर्वेषु वारं कार्येषु त्रया त्रिभुवनेश्वराः देवाः दिशन्तु न सिद्धिं ब्रह्म ईशान जनार्दनाः। विश्वेशं माधवं ढुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिमा। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। नवग्रह देवताओं का स्मरण कीजिए। ओम। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्र शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। सर्वे ग्रहा शान्तिकरा भवन्तु। सर्वे ग्रहा शान्तिकरा भवन्तु। अब दुर्गा माता जी का ध्यान कीजिए, हाथ में पुष्प ले लीजिए। कालाभ्राभां कटाक्षैः हरिकुलभयदामौलिबदिन्दूरेखां शङ्खं चक्रं कृपाणं त्रिशिखम् अपि करैः उद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनम् अखिलं तेजसा पूरयन्तीं ध्यायेद दुर्गा जया आख्यां त्रिदशा परिव्रतां सेवितां सिद्धिकामहि। ॐ विद्युद्धाम समप्रभां मृगपतिस्कन्द स्थितां भीषणां कनयाभिकरवालखेटविलसत्हस्ताभियासेवितां हस्तैः चक्रगदाशिखेटविशिखां चापं गुणं तर्जनि बिभ्राणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। आवाहन कीजिए माँ भगवती को, बुलाएं माँ आ जाओ और आकर के आसन ग्रहण करो, हम आपके बच्चे आपको पुकारते हैं। आगच्छ त्वं महादेवी स्थाने च अत्र स्थिरा भव, यावत् पूजां करिष्यामि तावत् त्वं सन्निधो भव। श्री जगदम्बायै दुर्गा देव्यै नमः। दुर्गा देवीम् आवाहयामि, आवाहनार्थे पुष्पांजलि समर्पयामि। पुष्प लेकर के माँ को आसन हेतु प्रदान करें। अनेक रतन संयुक्तं नानामणि गणान्वितं इदं हेममयं दिव्यं आसनं प्रतिगृह्यताम्। श्री जगदम्बायै दुर्गा देव्यै नमः। आसनार्थे पुष्पाणि समर्पयामि। माँ के चरण धुलवाएं। अनेक रतन पाद्योपाद्यं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। अब जल में चंदन पुष्प अक्षत लेके अर्पित करें। हस्तो अर्घ्यं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। आत्मन हेतु प्रदान करें। आत्मन्यं जलं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। स्नान हेतु जल अर्पण करें। स्नानार्थं जलं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। पंचामृत स्नान भगवती माँ को करवाएं। पंचामृत स्नानं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। पंचामृतं स्नानं उपरान्ते आत्मन्यं जलं समर्पयामि। जल में गंध डाल करके भगवती माँ को स्नान हेतु अर्पण करें। गंधोदक स्नानं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। गंधोदक स्नानं उपरान्ते आत्मन्यं जलं समर्पयामि। शुद्ध जल से भगवती माँ को स्नान करें। शुद्धोदक स्नानं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै। शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि। वस्त्र उपवस्त्र और कंचुकी माँ भगवती को भेंट करें। वस्त्रम उपवस्त्रम कंचुकीयं च समर्पयामि। श्री जगदम्बायै दुर्गा देवी। वस्त्रांते आत्मनीयं जलम समर्पयामि। अब चंदन का तिलक भगवती माँ को अर्पण करें। चंदनम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। हरिद्रा चूर्ण भगवती माँ को अर्पण करें। हरिद्रा चूर्णम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। कुमकुम का तिलक माँ को लगाएं। श्री जगदम्बायै दुर्गा देव्यै नमः। कुमकुमं समर्पयामि। सिंदूर अर्पण करें। सिंदूरम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। पुष्पमाला माँ भगवती को अर्पण करें। पुष्पमालां समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। धूप दिखाएं और हाथ धो लें। धूपम अग्रापयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। दीप दिखाएं और फिर हाथ धो लें। दीपम दर्शयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। नैवेद्य माँ भगवती को अर्पण करें। नैवेद्यम निवेदयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। नैवेद्यान्ते आत्मन्यं जलं समर्पयामि। ऋतुफल भगवती माँ को भेंट करें। ऋतुफलानि समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। फलान्ते आत्मन्यं जलं समर्पयामि। तांबुल भेंट करें। तांबूलम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। द्रव्य दक्षिणा भगवती माँ को अर्पण करें। द्रव्य दक्षिणां समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। कर्पूर प्रज्वलित कर लें और आरती माँ को दिखाएं। कर्पूरार्तिकयं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। एक प्रदक्षिणा माँ के चारों तरफ लगाएं। प्रदक्षिणां समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। अंजलि बना करके हाथों में पुष्प लेकर के भगवती माँ को अर्पण करें। मंत्र पुष्पांजलि समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। मंत्र पुष्पांजलि समर्पयामि। अब हाथ जोड़ें और नमस्कार करें। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्री जगदम्बायै दुर्गा देव्यै नमः। नमस्कारान् समर्पयामि। अब भगवती माँ से प्रार्थना करें, क्षमा हेतु याचना करें। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं तदस्तु। श्री जगदम्बायै दुर्गा देव्यै नमः। क्षमा याचनां समर्पयामि। हाथ जल लेकर के अर्पण करें। ओम तत्सत् ब्रह्मार्पणमस्तु। विष्णवे नमः नमः विष्णवे नमः। विनियोग हेतु हाथ में जल लीजिए। ओम दिव्यः कवचम। ओम श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप् छन्दः चामुण्डा देवता अन्यायोक्तमात्रो बीजं दिगबन्ध देवताः तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्सति पाठांगत्वेन जपे विनियोगः। ॐ नमश्चण्डिकाय मार्कण्डे। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं विना यत्ना कस्यचित् आख्यातं तत् मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुनि। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणि तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरी इति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तानि एतानि नामानि ब्रह्मणैव महात्मना अग्निना दीयमानस्तु शत्रुमध्ये गतोरणे विषमये दुर्गमे चैव भयार्ताः शरणं गताः। न तेषां जायते किञ्चिद् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि। येस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वामस्मरन्ति देवेशि रक्षसे तात न संशया। प्रेतसंस्था तु चामुण्डा वाराही महिषासना इन्दरी गत्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहन लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहन ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता इत्येता मातरा सर्वा सर्वयोग समन्विता। नाना आभरण शोभाढ्या नाना रत्नोपशोभिताः दृश्यन्ते रथमारूढ़ा दिव्य क्रोध समाकुलाः। शङ्खं चक्रं गदां शक्तिं हलं चामुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शारङ्गम् आयुधम् उत्तमं दैत्यानां देहनाशाय भक्तानाम् अव्ययाय च धारयन्ति आयुधानि इत्थं देवानां चाहिताय वै। नमस्ते अस्तु महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशने। त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धनि प्राच्यां रक्षतु मामिन्द्री आग्नेयाम् अग्निदेवता दक्षिणे अवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहन। जया मे चाग्रता पातु विजया पातु पृष्ठता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतनी रक्षे उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवो रक्षेत यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खनी चक्षुषो मध्ये श्रोत्रयो द्वारवासनि कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे च अमृतकला जिह्वायां च सरस्वती दन्तां रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहि कण्ठे नलिकां नलकूबरी हस्त्यो दण्डनी रक्षेत् स्कन्द्यो खड्गनी रक्षेद बाहुनी वज्रधारणी हस्त्यो दण्डनी रक्षेत् चाङ्गुलीषु च नखांसुलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी तनो रक्षेत महादेवी मनः शोकविनाशनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामीढं गुदे महिषवाहिनि कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनि जङ्घे महाबला रक्षे सर्वकामप्रदायिनि गुल्फ्यो नारसिंही च पादा पृष्ठे तु तेजति पादाङ्गुलीषु श्रीरक्षे पादाधस्थलवासिनी नखादृष्टा कराली च केशाश्चैवैवम् ऊर्ध्वकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसानि अस्ति मेदांसि पार्वती अन्त्राणि कालरात्रिश्चाप्यतं च मुकुटेश्वरि पद्मावती पदं कोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभिद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेत मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणि शोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजतमश्चैव रक्षेत नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशा कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रनी गोत्रम् इन्द्राणि मे रक्षेत् पशून मे रक्षचण्डिके पुत्रान् रक्षेत् महालक्ष्मी भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेत् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वथा स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत तु यदि इच्छेत शुभमात्मन कवचेनावृता नित्यं यत्र यत्र एव गच्छति तत्र तत्र अर्थलाभश्च विजया सार्वकामिका यं यं चिन्त्यते कामं तं तं प्राप्नोति निश्चितम् परम् ऐश्वर्यम् अतुलं प्राप्स्यते भूतले पुमा निर्भयो जायते मर्त्या संग्रामेषु अपराजिता त्रैलोक्ये तु भवेत् पूज्या कवचेन आवृता पुमा इदं तु देव्या कवचं देवानामपि दुर्लभं या पठे प्रियतो नित्यं त्रिसन्ध्यं श्रद्धयान्विता दैवी कला भवेत् तस्या त्रैलोक्येषु अपराजिता जीवेद वर्षशतं साग्रम् अपामृत्यो विवर्जिता नश्यन्ति व्याध्या सर्वे दूता विस्फोटकादय स्थावरं जङ्गमं चैव कृत्रिं चापि यद्विषम् अभिचाराणि सर्वाणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखे चराश्चैव जलजाः च उपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षस बेतालः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् कवचे हृदि संस्थिते मानोन्नति भवेत राज्ञा तेजो वृद्धिकरं परं यशसा वृद्धते सोऽपि कीर्तिमण्डितभूतले जपेत सप्ततिं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सा शैलवनकाननम्। तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी। देहान्ते परमं स्थानं यत्सुरै अपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता लभते परमं रूपं शिवेन सह मोदते। ओम दिव्या कवच। हाथ में जल लीजिए विनियोग हेतु। अथ अर्गला स्तोत्र विनियोगः। ओम अस्या श्री अर्गला स्तोत्र मंत्रस्य विष्णुः ऋषि अनुष्टुप् श्री महालक्ष्मी देवता श्री जगदम्बा प्रीतये सप्तशती पाठांगत्वेन जपे विनियोगः। ओम नमश्चंडिकायै मार्कंडे वाच। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय देवी चामुंडे जया भूतार्तिहारिणी जया सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैतविद्रावी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्ड विनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूम्रक्षस्ये च मर्दनि। रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनि। रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्यारूपचरिते सर्वशत्रुविनाशिनि। रूपं देहि जयं देहि यशो देहि दिशो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि दिशो जहि स्तुवद्भयो भक्तिपूर्वं त्वामचण्डिके व्याधिनाशिनि। रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वाम् अर्चयन्ति इह भक्तितः। रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि दिशो जहि देहि दिशां विदेहि बलमुच्चैः। रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देहि कल्याणं विदेहि परमाश्रियं। रूपं देहि जयं देहि यशो देहि दिशो जहि सुर असुर शिरो रत्नानि कृष्णचरणयम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्ड दैत्य दर्पघने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्रा संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णे संस्तुते देवी शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलासुता नाथ संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणी पति सद्भाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दोदंड दैत्य दर्प विनाशनी। रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्त जना उद्दाम दत्त आनंद उद्यम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। पत्नी मनोरमा देहि मनोवृत्त अनुसारिणी तारिणीं दुर्ग संसार सागरस्य कुलोद्भवम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेत् नरः स तु सप्तशती संख्या वरम् आप्नोति संपदा। ओम दिव्यार्ला फिर से हाथ में कर लीजिए। अथ कीलकम विनियोग। ओमस्या श्रीकीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तति पाठं गत्वेन जपे विनियोगः। नमस्तंडिकाय। मार्कण्डेय उवाच। ओम विशुद्ध्यान देहाय त्रिवेदी दिव्य चक्षुषे श्रेया प्राप्ति निमित्ताय नमः सोमार्थधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामविकीलकं सोऽपि क्षेमम् अवाप्नोति सततं जाप्य तत्परा। सिद्ध्यन्ति उच्चाटना आदीनि वस्तूनि सकलानि अपि अतेन सत्वतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो न औषधं त्यत्र न किञ्चित् अपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राणि अपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्व एवम् इदं शुभं स्तोत्रं वै चण्डिकायाः तु तच्च गुप्तं चकार सा समाप्ति न च पुण्यस्य तां यथावत् नियन्त्रयानम्। सोऽपि क्षेमम् अवाप्नोति सर्वम् एवं न संशया। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहिता ददाति प्रतिगृह्णाति नान्यथा एषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विद्यायैनां नित्यं जपति संस्फुटं सा सिद्धा सा गणा सोऽपि गन्धर्वो जायते नर। न चैव अपि अर्था तस्य भयं क्वापि इह जायते। नापामृत्युवशं याति मृतो मोक्षम् अवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजनि तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं। शनै तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्ति उच्चकैः भवति एव समग्रापि तथा प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्ये आरोग्य संपदा शत्रुहानि परो मोक्षः स्तूयते सा न किं जनैः। ॐ दिव्याकीलस्तोत्रम्। ॐ तन्त्रोक्तं रात्रि सूक्तम्। ॐ विश्वेश्वरी जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णु अतुलां तेजसः प्रभु। ब्रह्मोवाच। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारा स्वरात्मिका सुधा त्वम् अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। अर्थमात्रा स्थिता नित्या यानुचार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा। त्वया एतद्धार्यते विश्वं त्वया एतत्सृज्यते जगत् त्वया एतत्पाल्यते देवी त्वम् असि अन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालनी तथा संवृतिरूपान्ते जगतो अस्या जगन्मयि। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी। प्रकृतिस्त्वं च सर्वस्य गुणत्रया विभाविनी। कालरात्रि महारात्रिः मोहरात्रि च दारुणा। त्वं श्री त्वं ईश्वरी त्वं ह्री त्वं बुद्धि बोधलक्षण। लज्जा पुष्टि तथा तुष्टि त्वं शान्ति अक्षान्त्यैव च। खड्गनी शूलनी घोरा गदनी चक्रनी तथा शङ्खनी चापनी बाणा भुशुण्डी परिघायुधा। सौम्या सौम्यतर अशेषा सौम्येभ्यात्वति सुन्दरी। पराप्राणां परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचित् वस्तु सतत् सतसत्त्वाखिलात्मिके तत्ते सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा। यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुम् ईश्वर। विष्णु शरीरग्रहणम् अहम् ईशान एव च कारितास्ते यतो अता त्वां कः स्तोतुं शक्तिमान् भवेत्। सा त्वमित्थं प्रभावै स्वयि उदारे देवी संस्तुता। मोह्यातौ दुराधर्षो असुरो मधुकैटभौ। प्रबोधं च जगत्स्वामी नियतामत्यतो लघु। बोधश्च प्रियतामस्य हन्तुम् अतो महा। तन्त्रोक्तं देवी सूक्तं। नमो दिव्ये महादिव्ये शिवायै सततं नमः। नमः प्रकृत्ये भद्रायै नियता प्रणता स्मतां। रौद्रायै नमो नित्यायै गौर्यधात्रे नमो नमः। ज्योत्स्नायै चेन्दुरूपिणी सुखायै सततं नमः। कल्याणी प्रणतां वृद्ध्यै सिद्ध्ये कुर्मो नमो नमः। नृत्यै भूभृतां लक्ष्मी शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै दिव्यकृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतना इति अभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु अक्षान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै नमस्तस्यै नमस्तस्यै। ये नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण कृष्णं तद्व्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः। अस्तुतासुरैः पूर्वमभीष्टसंशया तथा सुरेन्द्रेन्दिनेषु सेविता करोतु सा न शुभेतु ईश्वरी शुभानि भद्राणि अभियन्तु चापदा। या साम्प्रतं चोद्वतादित्येतापि तैः अस्माभिः ईशा चासुरैः नमस्यते। या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्ति विनम्रमूर्तिभिः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। जो देवी सब प्राणियों में। ચેતનભાઈ હાજર છે? પેલા રૂપલબેન તમે ગાઈ લ્યો. ચેતનભાઈ, રૂપલબેન તમે ગાઈ લ્યો. રાજેશ્વરી બેન ભાવનગર વાળા આવતીકાલે તમે ગાજો. કે તમે હમણાં મેસેજ. હરી આવી બાજુટલી લઈ. हाँ गाओ रूपलबेन તમે. हाँ किसको बोलना, किसको करना पहले? हाँ ये हो गई, अनम्यूट हो गई। हाँ, नारायण नारायण दीदी सबको प्रणाम करती हूँ। मारी तारू कंकु खर्यो ने सूरज उग्यो, मारी तारू कंकु खर्यो ने सूरज उग्यो, जगमाते जाणे प्रभुताए पाग मूक्यो, કંકુ ખર્યો ને સૂરજ ઉગ્યો, મારી તારું કંકુ ખર્યું ને सूरज उग्यो, मंदिर सरजायो ने घंटाराव गाज्यो, नभनो चंदरो my आँख्यो मांज्यो, દીવો થવા મંદિરનો ચાંદો. સૂરજ ઉગ્યો, માડી તારું કંકુ ખર્યું ને સૂરજ ઉગ્યો. માવડીની કોટમાં ચાંદન તારા, જનની આંખ્યુંમાં પૂનમની જ્યોતિ, છડી રે પુકારી માની મોરલો ટહુક્યો, કંકુ ખર્યું ને સૂરજ ઉગ્યો, માડી તારું કંકુ ખર્યું ને સૂરજ ઉગ્યો. નોરતાના રથના ઉઘરારી વાગ્યા, અજવાળી રાતે my અમરત ઢોળ્યા, ગગનનો ગરબો માના ચરણોમાં ઝૂક્યો, કંકુ ખર્યું ને સૂરજ ઉગ્યો, માડી તારું કંકુ ખર્યું ને સૂરજ ઉગ્યો, સૂરજ ઉગ્યો, સૂરજ ઉગ્યો. ધન્યવાદ બેટા, રૂપલ બેટા, બહુ ધન્યવાદ. બહુ ભાવમાં ભાવમાં થઈ ગઈ હે છોકરી. धन्यवाद। बहुत अच्छा। सर, हाँ, बहुत अच्छा। सर, आज चेतन भाई नहीं गा रहे हैं, वो थोड़ा बिजी है। ठीक है। तो कोई बात नहीं। तो मेहता सर, आप जो स्तोत्र बोल रहे हैं। मेहता साहब वो कर रहे, ठीक है। ओम श्री दुर्गायै नमः। श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच, शतनाम प्रवक्ष्यामि शृणुष्वकमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चण्डघण्टा महातपः, मनोबुद्धिरहङ्कारा चित्तरूपा चिताचितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनन्ता भावनी भाव्या भव्या भव्या सदा गति, शाम्भवी देवमाता च चिन्ता रतनप्रिया सदा, सर्वविद्या दक्ष कन्या दक्ष यज्ञे विनाशिनी, अपर्णानेकवर्णा च पाटला पाटलावती, पटाम्बर परिधाना कलमञ्जीर रञ्जनी, अभ्यविक्रमा क्रूरा सुन्दरी सुरसुन्दरी, वनदुर्गा च मातङ्गी मतङ्ग मुनिपूजिता, ब्राह्मी महेश्वरी चैन्द्री कौमारी वैष्णवी तथा, चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृति, विमलोत्कर्षणी ज्ञाना। क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहन निशुंभ शुंभ हननी महिषासुरमर्दनी मधुकैटभ हंत्री च चंडमुंड विनाशनी सर्वासुर विनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारणी तथा अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवती यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी या इदं परपठे नित्यं दुर्गानां शताष्टकं न साध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तनीमैव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं कुमारीं पूजित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूज्येत परया भक्त्या पठेनां शताष्टकम् तस्य सिद्धिर्भवे देवी सर्वैः राजानुदास्यतां यान्ति राज्ये श्रियं वाप्नुयात् गोरोचना लक्तकङ्कुमेन सिन्दूरे कर्पूरमधुत्रयेन विलिख्येऽन्तरं विधिना विधिज्ञो भवे सदा धार्यते पुरारि भौमावस्या निशामग्रे चन्द्रे शताभिषां गते विलिख्ये परपठे स्तोत्रं स भवे सम्पदां पदम्। इति श्री विश्वसारतन्त्रे दुर्गा स्तोत्रशतनाम स्तोत्रम्। देखो, जो मेहता साहब ने आज सुनाई ना, ये भी टाइम डिसाइडेड होता है। आज मंगलवार है ना जी। इसमें लिखा हुआ है कि भौम अमावस्या की, मतलब मंगलवार को अगर कभी अमावस्या पड़ जाए तो मध्य रात में जब चंद्रमा कुंभ राशि के सदवसा नक्षत्र में हो, उस समय इस स्रोत का जो पाठ करता है वह संपत्तिशाली हो जाता है। कम से कम दुर्गा की पूजा करके 108 पाठ करे तथा दशांश हवन करे। ये मंगलवार के दिन का इसी में लिखा हुआ है। तो आज वो सही दिन अपने आप ही आ गया और मेहता साहब ने वो कर दिया। आप सबके लिए बहुत अच्छा फलीभूत हो। आभार आपका। चलिए आरती के लिए दीप प्रज्वलित कर लें। यस, दीप प्रज्वलित करो। यस। मामुंडी आरती कोरमा। नीरांजनं सुमंगल्यं कर्पूरेण समन्वितं चंद्र अर्कवहनि सदृशं महादेवी नमोस्तुते। जय अम्बे गौरी मैया, जय श्यामा गौरी, तुमको निश दिन ध्यावत, मैया जी को सदा ही मनावत, हरि ब्रह्मा शिवरी ओम। जय अम्बे गौरी मांग सिंदूर विराजत, टीको मृग मद को उज्जवल से दो नैना, निर्मल से दो नैना, चंद्र बदन नीको। ओम जय अम्बे गौरी, कनक समान कलेवर, रक्तांबर राजे, रक्त पुष्प गलमाला, रक्त पुष्प गलमाला, कंठन पर साजे। ओम जय अम्बे गौरी, के हरिवान राजत, खड़ग खपर धारी, सुर नर मुनि जन सेवत, सुर नर मुनि जन सेवत, तिनके दुख हारी। ओम जय अम्बे गौरी, कानन कुंडल शोभित, नासाग्रे मोती, कोटिक चंद्र दिवाकर, कोटिक चंद्र दिवाकर, समराजत ज्योति। ओम जय अम्बे गौरी, शुंभ निशुंभ विदारे, महिषासुर घाती, धूम्र विलोचन नैना, मधुर विलोचन नैना, निषदिन मद माती। ओम जय अम्बे गौरी, चंड मुंड संहारी, शोणित बीज हरे, मधुकैटभ दो मारे, मधुकैटभ दो मारे, सुर भयहीन करे। ओम जय अम्बे गौरी, ब्रह्मानी रुद्रानी, तुम कमला रानी, आगम निगम बखानी, चारे वेद बखानी, तुम शिव पटरानी। ओम जय अम्बे गौरी, 64 योगिनी गावत, नृत्य करत भैरव, बाजत ताल मृदंगा, बाजे बाजे ढोल मृदंगा, और बाजत डमरू। ओम जय अम्बे गौरी, तुम ही जग की माता, तुम ही हो भरता, भक्तन की दुख हरता, भक्तन की दुख हरता, सुख संपत्ति करता। ओम जय अम्बे गौरी, भुजा चार अति शोभित, वर मुद्रा धारी, मनवांछित फल पावत, मन इच्छा फल पावत, सेवत नर नारी। ओम जय अम्बे गौरी, कंचन थाल विराजत, अगर कर्पूर बाती, श्रीमान के तुम्हें राजत, धोला गढ़ में विराजत, कोटि रतन ज्योति। ओम जय अम्बे गौरी, श्री अम्बे जी की आरती जो कोई नर गावे, कहत शिवानंद स्वामी, भजत हरि हर स्वामी, सुख संपत्ति पावे। जय अम्बे गौरी, जय अम्बे गौरी, मैया जय श्याम गौरी, मैया जय आनंद करनी, मैया जय संकट हरनी, तुमको निश दिन ध्यावत, मैया जी को सदा ही मनावत, हरि ब्रह्मा शिवरी। ओम जय अम्बे गौरी, माँ जय अम्बे गौरी, मेरी जय अम्बे गौरी। अब पहले विसर्जन कर लें। यस। और फिर क्षमा प्रार्थना। हाँ। हाथ में पुष्प अक्षत ले लें, बाएं हाथ में रख लीजिए और दाहिने हाथ से इसको साथ साथ छोड़ते रहिएगा। ब्रह्मलोके गतो ब्रह्मा कैलाशे च महेश्वरः वैकुण्ठे च गतो विष्णु देवाः स्वर्गे च संस्थिता सूर्या कलिंग देशे च यामनं चंद्रमा गतः मंगला चापि अयोध्यायां कैलाशे च बुधो गतः सिंधु देशे गतो जीवः शुक्रभोज करे तथा शनि सौराष्ट्र देशे च राहु देशे च मलेच्छगे केतु च पर्वते देशे पाताले पन्नगा गताः सर्वे गच्छन्तु स्वस्थाने भक्तगणा हिताय। अब हाथ रोक लीजिए, पीछे पीछे बोलिए। लक्ष्मी गणपति चैव भक्तगण गृहे स्थितौ। फिर अक्षर छोड़िए। गच्छ गच्छ सुरश्रेष्ठा संस्थाने परमेश्वरा यमा ब्रह्माद्यो देवासु तत्र गच्छ हुताशनः। हाथ जोड़ें, क्षमा याचना हेतु सिर झुका करके माँ से प्रार्थना करें। माँ, हम आपके बच्चे हैं, त्रुटियां करते हैं, गलतियां हमसे हो जाती हैं, जाने अनजाने अगर जैसा भी हमसे भाव बन पाया हमने आपके चरण कमलों में अर्पण किया है। आप हमारे सब अपराध क्षमा करते हुए हमें अपनी शरण में लगाए रखें। सद्बुद्धि दें, शक्ति दें, भक्ति दें, अपनी कृपा सदैव हम पर बनाए रखें। ऐसा भाव लेकर के सिर झुकाइए, हाथ जोड़िए और क्षमा याचना गाइए। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दातायमिति मां मत्वा क्षमस्व परमेश्वरि। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरि। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बे चौचुरे यां गतिं समवाप्नोति नातं ब्रह्मादया सुराः। सापराधास्मि शरणं प्राप्त त्वां जगदम्बिके निदानीम् अनुकम्पयाहं यथरक्षिषि तथा कुरु। अज्ञानात् विस्मृते भ्रान्त्या यत्न्यूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरि। कामेश्वरी जगन्माता सच्चिदानन्द विग्रहे ग्रहाण स्वामी मां प्रीत्या प्रसीद परमेश्वरि। गुह्यति गुह्य गोप्ति त्वं ग्रहाणास्मत्कृतं जपं सिद्धि भवतु मे देवी तत्प्रसादात् सुरेश्वरि। यदक्षरं पदं भ्रष्टं मात्राहीनं च यत् भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरि। प्रसीद परमेश्वरि। प्रसीद परमेश्वरि। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम ओम नमो पार्वती पतये हर हर महादेव हर। क्षमा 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 क्षमा। सबका बहुत बहुत धन्यवाद। कुछ त्रुटि हो, गलती भी हो तो क्षमा करें। सब। क्षमा प्रार्थना इसीलिए मांगी जाती है कि गलती होती रहती है हम सबसे। माँ से मांगे, माँ के भक्तों से भी मांगे। हाँ नहीं, हाँ ठीक है। आज सारे माँ के रूप भी होते हैं आज। हाँ, आज तो भगवती का अद्भुत स्वरूप है, माँ गौरी का स्वरूप है, माँ गौरी की इसलिए आरती भी हुई आज। यस, हाँ। आप सबसे भी धन्यवाद सर। धन्यवाद। धन्यवाद सबको, धन्यवाद। कल लास्ट दिन है। आज एक कल लास्ट दिन है। यस। हाँ, कल लास्ट दिन है, कल सब साथ में मिलेंगे राजेश्वरी। लास्ट दिन बहन जी कभी नहीं होता। जी। अगला दिन फिर तैयार खड़ा होता है। हाँ, अगले बार फिर आ जाएंगे। हाँ, माँ के नाम की ये अलग बात है कि यहाँ नवरात्रि। धन्यवाद, धन्यवाद, धन्यवाद सबको, धन्यवाद। प्रणाम। धन्यवाद, धन्यवाद, धन्यवाद। हरिओम साहब, सभी को हरिओम साहब। धन्यवाद, धन्यवाद दीदी। Thank you Narayan. सबको शुभकामनाएं। सभी का आभार, यादव साहब आपको ढेर सारा नहीं नहीं प्रणाम। प्रभु, आप और सब सो साहब आपकी आशीष हाँ, सभी लोग सही इम्पोर्टेंट हैं। है। और मैन तो ये कल्पना जी को है जो उनके दिमाग में बात आ जाती है हमने ये करना है तो वो कर लेते हैं, बस वो हम तुम तो करने वाले हैं, है ना? भगवती ही डालती हैं। बस बस इन्हीं के जैसे दिमाग में जो भी आता है ना माध्यम बने, साधन बने, कम से कम हाँ, बस भाव वो से साधन कितना माध्यम समय वो बनके अपने बात चरणों करवाने में वाली बिठा देती है। सबको। ठीक है जी, है ना? धन्यवाद। नमस्कार प्रणाम। आप सबको। धन्यवाद, प्रणाम। प्रणाम।